हृदयकमलमध्ये राजितं निर्विकल्पम् सदसदखिलभेदामेकस्वरूपम् प्रकृतिविकृतिशून्यम् नित्यमानन्दरूपम् प्रकृतिविकृतिशून्यम् नित्यमानन्दरूपम् विमलपरमहंसम् रामकृष्णं भजामः विमलपरमहंसं रामकृष्णं भजामः देवगृहे परमहंसस्य अस्थिनः नित्यपूजा बलरामस्य गृहात् परमहंसस्य अस्थि आनीय देवगृहे स्थापितमस्ति तस्य नित्यपूजा क्रियमाणा अस्ति शशिः श्रीरामकृष्णस्य नित्यपूजादायित्वं स्वीकृतवान् अस्ति मठस्य कार्यकलापानां दायित्वं नरेन्द्रेण स्वीकृतमस्ति युवकशिष्यैः नायकत्वेन स्वीकृतः नरेन्द्रः तदा तदा स्वस्य सोदरशिष्यान् जप तप ध्यानादिकमेव भगवद्गीतायामुक्तं निष्कामकर्म इति वदति आत्मनः आध्यात्मिकोन्नत्यर्थं स्वम् अवलम्बितवतः तान् अस्मभ्यं साधनम् अत्यन्तम् आवश्यकम् अस्माभिः साधनं न क्रियते चेत् अस्माभिः भगवत्साक्षात्कारं प्राप्तुं न शक्यते इति वदति नरेन्द्रः तस्य सोदरशिष्याः च तपोनिष्ठभावनया साधनरताः सन्ति भगवत्साक्षात्कारः एव तेषां जीवनस्य एकमात्रलक्ष्यम् वेदपुराणतन्त्रेषु उक्तान् सन्न्यासिजीवनस्य नियमान् सर्वान् आतृप्ति ते अभ्यस्यन्तः सन्ति तेषां समग्रं समयं जप तपस्वाध्यायप्रवचनादिभिः यापयन्तस्सन्ति यदि भगवदानन्दानुभवः न लभ्यते तर्हि तेषां समग्रं जीवनमेव नष्टं भवेत् इति ते चिन्ताग्रस्ताः भवन्ति ते, ते एकाकिनः सन्तः कदाचित् वृक्षस्य अधः कदाचित् श्मशाने कदाचित् गङ्गातीरे जपतपादिषु प्रवर्तन्ते कदाचित् मठस्य प्रकोष्ठे एव समग्रं दिनं जपतपादिभिः कालं यापयन्ति कदाचित् गातुं नर्तितुं सर्वे सम्मिलन्ति भगवत्साक्षात्कारं प्राप्तुं उत्कण्ठमानाः ते सर्वे भगवत्साक्षात्कारं प्राप्तुं स्वस्य समग्रं जीवनं दातुं सिद्धाः सन्ति सप्ताशीत्युत्तर अष्टादशशततमवर्षस्य मासस्य एकविंशः दिनाङ्कः शिवरात्रिः सोमवासरः नरेन्द्रराखालनिरञ्जनादिभिः शिवरात्रिव्रताचरणम् नरेन्द्रः राखालः निरञ्जनः शरच्चन्द्रः शशिः कालीप्रसादः बाबुरामः तारकः शारदाप्रसन्नः च एते वराहनगरस्य मठे वसन्तः सन्ति अद्य शिवरात्रिः इति कारणात् सर्वैः उपवासव्रतं स्वीकृतमस्ति शरच्चन्द्रः कालीप्रसादः निरञ्जनः

नरेन्द्रस्य पितुः मरणानन्तरं तस्य गृहजनाः एकस्मिन् व्याज्ये लग्नाः सन्ति तदर्थं नरेन्द्रः प्रातः एव कल्कत्तां गतवान् अस्ति मास्टरः प्रातः नववादने मठम् आगतवान् तं दृष्ट्वा तारकः तुष्ट्वा राखालेन साकं शिवसम्बद्धगीतं गायन्नस्ति ताथय इति नृत्यति बं बब इति कपोलौ वादयन् डमरुः करोति डिमि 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 शब्दम् कण्ठे लम्बिता कपालमाला तस्य जटास्थगङ्गा गर्जति त्रिशूलादागच्छन्नलः विराजते मौलिबन्धः धक् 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 इति शोभते तस्य शशाङ्कः ज्वलति राकालतारकौ एतद्गीतं गायन्तौ नृत्यन्तौ स्तः इदानीं कतिपयदिनेभ्यः पूर्वं नरेन्द्रः एतद्गीतं रचितवान् आसीत्